महापद्माद्रमहापशुपदास्त्रासनाद्रमहापशुपदास्त्रमूर्तये नमः। पंचवक्त्रं महाघोरं दशभागं त्रिलोचनं भास्वरं जोग्रं कृष्णपिङ्गोर्धके खड्गकेनकनारासद्धनसूत्राङ्गमण्डलो शान्तिकराजी नमः। दक्षिणे मुग्रविद्याकराजी नमः। उत्तरे हुमिपुदिताकराजी नमः। पश्चिमे निवर्तिकलाजी नमः। इति सम्पूज्य नाभो ओं ह्रीं क्रियाशक्तये नमः। कोष्ठे महानादब्रह्मणे नमः। नाडीसन्धानार्थम् आचार्यः नाडीसन्धानार्थं मूलेनाहुतित्रयं दशकं कृत्वा ऐं ह्रीं श्रीं देवी स्वाहा, ऐं ह्रीं श्रीं देवी स्वाहा, ऐं ह्रीं श्रीं देव्यै स्वाहा, ऐं ह्रीं श्रीं देव्यै स्वाहा, ऐं ह्रीं श्रीं देवी स्वाहा, ऐं ह्रीं श्रीं देव्यै स्वाहा, देवी स्वाहा, देव्यै स्वाहा। आचार्यः ब्रह्मभागशुद्धिः कुण्डे ओं माधाशङ्करे नमः इति सम्पूज्य आहुतित्रयं दत्त्वा आत्मतत्त्वासनाद नमः। अधिपतये ब्रह्मासनाद नमः इति सम्पूज्य ॐ प्रचीदत्वाद नमः, श्रीकण्ठाद नमः, दलितत्वाद नमः, दलेनाद नमः, अग्निदत्वाद नमः, दिशान्वितये नमः, वादिलत्वाद नमः, बादरिषणे नमः, व्यमदत्वाद नमः, सूक्ष्माद नमः, गन्धदत्वाद नमः, गन्धाङ्गाद नमः, रसदत्वाद नमः, जलदाद नमः, भूतत्वाद नमः, भर्मदे नमः, स्वर्गदत्वाद नमः, बडवत्राद नमः, सूक्ष्मनादाद नमः, घृणानन्दाद नमः, वायुत्वाद नमः, दुर्गते नमः, रमणाद नमः, वायुत्वाद नमः, सामराज नमः, दुन्दुभजे नमः, नारदाय नमः, विलुम्बकाय नमः, नमः, महामत्राय नमः, मूर्तये स्वाहा, वायुमूर्तये स्वाहा, मूर्तये स्वाहा, मूर्तये स्वाहा, धारिकाशयमूर्तये स्वाहा, धारिकाय स्वाहा, हितमती स्वाहा, उग्राय स्वाहा, ज्योत्स्नाय स्वाहा, चेतनाय स्वाहा, बलोकिराय स्वाहा, धारी स्वाहा, विभवी स्वाहा। आचार्यः ओं हां ओं ह्रीं ब्रह्मणे स्वाहा इति आहुतित्रयं दत्त्वा सन्तानहोमक्रमेण आहुतित्रयं दत्त्वा ओं हों ईशानमूर्ताय कुमारी स्वाहा, रुद्राय स्वाहा, गङ्गाजी स्वाहा, गणाम्बिकाजी स्वाहा, सत्त्वदानमूर्तये अम्बिकाजी स्वाहा।